कर्णाजामा अवलिता रौद्रा नभो रूपाः पार्जन्याः ॐ सुजातो ज्योतिका सहसर्म परूथमा सदस्वाहा ओ अग्ने विश्वरूपगो संयस्व विभावसो ओम यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यः सहजं पुरस्तात् आयुष्यमग्रं प्रतिमुञ्च सुपरं यज्ञोपवीतं फलमस्तु तेजः जातमग्रतः देवा अयजन्त साध्या रेखायश्च जेत् श्रीखण्डं चन्दनं दिव्यम् ॐ यत्पुरुषं व्यददो कतिधाव्यकल्पयन् कवचिने च नमो भर्मिणे च भरुथिने च नमः श्रुताय चतुर्दशेन च नमो दुन्दुभ्याय च हनन्याय च भगवते साम्ब